सर्वधर्मस्थापकस्त्वं सर्वधर्मस्वरूपकः सर्वधर्मस्थापकस्त्वं सर्वधर्मस्वरूपकः आचार्याणां महाचार्य रामकृष्णाय ते नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां तां शारदां प्रणमाम्यहम्। श्रीगुरुभ्यो नमः। हरिः ओम्। सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। हरिः ओम्। जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीगुं शरणमहम् प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान ऊर्वी भवातोकायतनयाय संयोः विश्वानिनो दुर्गः जातवेदः सिन्धुन्दनावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकम् बोध्यवितातनूनाम् पृतनाजितगम् सहमानमुग्रमग्निगुम् हुवेम परमात्सधस्थात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवम् पिप्रयस्मास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीम् लोक इह मादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्। सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ तत्सत्।
ॐ ध्यायेत् चित्तसरोजस्थाम् सुखासीनाम् कृपामयी प्रसन्नवदनां देवी द्विभुजां स्थिरलोचना आलुलायितकेशार्ध वक्षस्थलविमण्डिताम् श्वेतवस्त्रावृतार्धाङ्गाम् हेमालङ्कारभूषिताम् स्वक्रोडन्यस्तहस्ताञ्च ज्ञानभक्तिप्रदायिनीम् शुभ्रां ज्योतिर्मयी जीवपापसन्तापहारिणी रामकृष्णगतप्राणाम् तन्नामश्रवणप्रियाम् तद्भावरञ्जिताकाराम् जगन्मातृस्वरूपिणी जानकीराधिकारूपधारिणी सर्वमङ्गलाम् जानकीराधिकारूपधारिणी सर्वमङ्गलाम् चिन्मयीं वरदां नित्याम् शारदां मोक्षदायिनीं चिन्मयीं वरदां नित्याम् शारदां मोक्षदायिनीं गुरुचरणा नमन करो मैं गुरुचरणा भवभयहरणा वन्दित चरणा करण प्रणत जन सुशरणा करण प्रणत जन सुशरणा नमन करो मैं गुरुचरणा नमन करो मैं गुरुचरणा कलिमलहरण सदसुत कारण कलिमलहरण सदसुत कारण अभय वितरण जगदोद्धरण अभय वितरण जगदोद्धरण पातकहरण शरण पातकहरण गुरुचरण नमन करो मैं गुरुचरण नमन करो मैं गुरुचरण भवभयहरण वन्दित
करो